जय माँ कुलदेवी। कुल की रक्षा करने वाली दिव्य माता, हर पीढ़ी की आधार शक्ति कुलदेवी। जब अदृश्य विघ्न, ग्रह दोष और पितृ क्लेश परिवार को घेर लेते हैं, तब केवल कुलदेवी की शरण ही सुरक्षा कवच बनती है। यह गुप्त कुलदेवी रक्षा स्तोत्र भक्त को अदृश्य संकटों से बचाकर कुलवंश में शांति, समृद्धि और दिव्य आशीर्वाद का संचार करता है। तो चलिए प्रारंभ करते हैं इस दिव्य स्तोत्र पाठ को। श्री गुप्त कुलदेवी रक्षा स्तोत्रम्। नमस्ते गुप्तरूपेण कुलसंरक्षणेश्वरी, भक्तानां वरदा नित्यं दुर्गां दुष्टविनाशिनीं। कुलदोषप्रशमने त्वं शक्तिः परमेश्वरी, गृहशान्तिप्रदात्री च नमो गुप्ते नमोऽस्तु ते। पितृशापहरां देवी ग्रहपीडाप्रणाशिनी, रक्ष मां सर्वदा माता भवदया नमोऽस्तु ते। दुश्चिन्ता दुःस्वप्ननाशे त्वं हि शरणदायिनी, गूढसेव्ये महेशानी कुलदेवी नमोऽस्तु ते। सर्वरोगहरां देवी सङ्कटत्राणकारिणीं, शुभदां मङ्गलां देवीं नमामि कुलदेव्यतां। सदा गुप्तगृहस्थायै मातृरूपेण संस्थितां, श्रीं ह्रीं क्लीं बीजरूपां तां वन्दे भक्तिपरायणां। नारीणां कुलरक्षायै नराणां च कृपालुके, गूढमन्त्रजपप्रिया नमस्ते कुलपूजिते। दीनबन्धुं कृपामय्यं दारिद्र्यं हरवल्लभे, त्वमेव मातरं जान्मि रक्ष मां भयतः सदा। गूढपूजा समायुक्ता ये त्वां भक्त्या स्मरन्ति च, तेषां कष्टं नश्यन्त्येव सिद्धिर्भवति निश्चिता। एषा रक्षा कुलस्तुतिः गुप्तदेव्यै समर्पिता, यः पठेत् श्रद्धया नित्यं स जातो न भयङ्करः। नमस्ते गुप्तरूपेण कुलसंरक्षणेश्वरी, भक्तानां वरदा नित्यं दुर्गां दुष्टविनाशिनीं। कुलदोषप्रशमने त्वं शक्तिः परमेश्वरी, गृहशान्तिप्रदात्री च नमो गुप्ते नमोऽस्तु ते। पितृशापहरां देवी ग्रहपीडाप्रणाशिनी, रक्ष मां सर्वदा माता भवदया नमोऽस्तु ते। दुश्चिन्ता दुःस्वप्ननाशे त्वं हि शरणदायिनी, गूढसेव्ये महेशानी कुलदेवी नमोऽस्तु ते। सर्वरोगहरां देवी सङ्कटत्राणकारिणीं, शुभदां मङ्गलां देवीं नमामि कुलदेव्यतां। सदा गुप्तगृहस्थायै मातृरूपेण संस्थितां, श्रीं ह्रीं क्लीं बीजरूपां तां वन्दे भक्तिपरायणां। नारीणां कुलरक्षायै नराणां च कृपालुके, गूढमन्त्रजपप्रिया नमस्ते कुलपूजिते। दीनबन्धुं कृपामय्यं दारिद्र्यं हरवल्लभे, त्वमेव मातरं जान्मि रक्ष मां भयतः सदा। गूढपूजा समायुक्ता ये त्वां भक्त्या स्मरन्ति च, तेषां कष्टं नश्यन्त्येव सिद्धिर्भवति निश्चिता। एषा रक्षा कुलस्तुतिः गुप्तदेव्यै समर्पिता, यः पठेत् श्रद्धया नित्यं स जातो न भयङ्करः। नमस्ते गुप्तरूपेण कुलसंरक्षणेश्वरी भक्तानां वरदा नित्यं दुर्गां दुष्टविनाशिनीं कुलदोषप्रशमने त्वं शक्तिः परमेश्वरी गृहशान्तिप्रदात्री च नमो गुप्ते नमोऽस्तु ते। पितृशापहरां देवी ग्रहपीडाप्रणाशिनी रक्ष मां सर्वदा माता भवदया नमोऽस्तु ते। दुश्चिन्ता दुःस्वप्ननाशे त्वं हि शरणदायिनी गूढसेव्ये महेशानी कुलदेवी नमोऽस्तु ते। सर्वरोगहरां देवी सङ्कटत्राणकारिणीं शुभदां मङ्गलां देवीं नमामि कुलदेव्यतां। सदा गुप्तगृहस्थायै मातृरूपेण संस्थितां श्रीं ह्रीं क्लीं बीजरूपां तां वन्दे भक्तिपरायणां। नारीणां कुलरक्षायै नराणां च कृपालुके गूढमन्त्रजपप्रिया नमस्ते कुलपूजिते। दीनबन्धुं कृपामय्यं दारिद्र्यं हरवल्लभे त्वमेव मातरं जान्मि रक्ष मां भयतः सदा। गूढपूजा समायुक्ता ये त्वां भक्त्या स्मरन्ति च तेषां कष्टं नश्यन्त्येव सिद्धिर्भवति निश्चिता। एषा रक्षा कुलस्तुतिः गुप्तदेव्यै समर्पिता। यः पठेत् श्रद्धया नित्यं स जातो न भयङ्करः। नमस्ते गुप्तरूपेण कुलसंरक्षणेश्वरी भक्तानां वरदा नित्यं दुर्गां दुष्टविनाशिनीं कुलदोषप्रशमने त्वं शक्तिः परमेश्वरी गृहशान्तिप्रदात्री च नमो गुप्ते नमोऽस्तु ते। पितृशापहरां देवी ग्रहपीडाप्रणाशिनी रक्ष मां सर्वदा माता भवदया नमोऽस्तु ते। दुश्चिन्ता दुःस्वप्ननाशे त्वं हि शरणदायिनी गूढसेव्ये महेशानी कुलदेवी नमोऽस्तु ते। सर्वरोगहरां देवी सङ्कटत्राणकारिणीं शुभदां मङ्गलां देवीं नमामि कुलदेव्यतां। सदा गुप्तगृहस्थायै मातृरूपेण संस्थितां श्रीं ह्रीं क्लीं बीजरूपां तां वन्दे भक्तिपरायणां। नारीणां कुलरक्षायै नराणां च कृपालुके गूढमन्त्रजपप्रिया नमस्ते कुलपूजिते। दीनबन्धुं कृपामय्यं दारिद्र्यं हरवल्लभे त्वमेव मातरं जान्मि रक्ष मां भयतः सदा। गूढपूजा समायुक्ता ये त्वां भक्त्या स्मरन्ति च तेषां कष्टं नश्यन्त्येव सिद्धिर्भवति निश्चिता। एषा रक्षा कुलस्तुतिः गुप्तदेव्यै समर्पिता। यः पठेत् श्रद्धया नित्यं स जातो न भयङ्करः। नमस्ते गुप्तरूपेण कुलसंरक्षणेश्वरी भक्तानां वरदा नित्यं दुर्गां दुष्टविनाशिनीं कुलदोषप्रशमने त्वं शक्तिः परमेश्वरी गृहशान्तिप्रदात्री च नमो गुप्ते नमोऽस्तु ते। पितृशापहरां देवी ग्रहपीडाप्रणाशिनी रक्ष मां सर्वदा माता भवदया नमोऽस्तु ते। दुश्चिन्ता दुःस्वप्ननाशे त्वं हि शरणदायिनी गूढसेव्ये महेशानी। कुलदेवी नमोऽस्तु ते। सर्वरोगहरां देवी सङ्कटत्राणकारिणीं शुभदां मङ्गलां देवीं नमामि कुलदेव्यतां। सदा गुप्तगृहस्थायै मातृरूपेण संस्थितां श्रीं ह्रीं क्लीं बीजरूपां तां वन्दे भक्तिपरायणां। नारीणां कुलरक्षायै नराणां च कृपालुके गूढमन्त्रजपप्रिया नमस्ते कुलपूजिते। दीनबन्धुं कृपामय्यं दारिद्र्यं हरवल्लभे त्वमेव मातरं जान्मि रक्ष मां भयतः सदा। गूढपूजा समायुक्ता ये त्वां भक्त्या स्मरन्ति च तेषां कष्टं नश्यन्त्येव सिद्धिर्भवति निश्चिता। एषा रक्षा कुलस्तुतिः गुप्तदेव्यै समर्पिता। यः पठेत् श्रद्धया नित्यं स जातो न भयङ्करः। नमस्ते गुप्तरूपेण कुलसंरक्षणेश्वरी भक्तानां वरदा नित्यं दुर्गां दुष्टविनाशिनीं। कुलदोषप्रशमने त्वं शक्तिः परमेश्वरी गृहशान्तिप्रदात्री च नमो गुप्ते नमोऽस्तु ते। पितृशापहरां देवी ग्रहपीडाप्रणाशिनी रक्ष मां सर्वदा माता भवदया नमोऽस्तु ते। दुश्चिन्ता दुःस्वप्ननाशे त्वं हि शरणदायिनी गूढसेव्ये महेशानी कुलदेवी नमोऽस्तु ते। सर्वरोगहरां देवी सङ्कटत्राणकारिणीं शुभदां मङ्गलां देवीं नमामि कुलदेव्यतां। सदा गुप्तगृहस्थायै मातृरूपेण संस्थितां श्रीं ह्रीं क्लीं बीजरूपां तां वन्दे भक्तिपरायणां। नारीणां कुलरक्षायै नराणां च कृपालुके गूढमन्त्रजपप्रिया नमस्ते कुलपूजिते। दीनबन्धुं कृपामय्यं दारिद्र्यं हरवल्लभे त्वमेव मातरं जान्मि रक्ष मां भयतः सदा। गूढपूजा समायुक्ता ये त्वां भक्त्या स्मरन्ति च तेषां कष्टं नश्यन्त्येव सिद्धिर्भवति निश्चिता। एषा रक्षा कुलस्तुतिः गुप्तदेव्यै समर्पिता। यः पठेत् श्रद्धया नित्यं स जातो न भयङ्करः। नमस्ते गुप्तरूपेण कुलसंरक्षणेश्वरी भक्तानां वरदा नित्यं दुर्गां दुष्टविनाशिनीं। कुलदोषप्रशमने त्वं शक्तिः परमेश्वरी गृहशान्तिप्रदात्री च नमो गुप्ते नमोऽस्तु ते। पितृशापहरां देवी ग्रहपीडाप्रणाशिनी रक्ष मां सर्वदा माता भवदया नमोऽस्तु ते। दुश्चिन्ता दुःस्वप्ननाशे त्वं हि शरणदायिनी गूढसेव्ये महेशानी कुलदेवी नमोऽस्तु ते। सर्वरोगहरां देवी सङ्कटत्राणकारिणीं शुभदां मङ्गलां देवीं नमामि कुलदेव्यतां। सदा गुप्तगृहस्थायै मातृरूपेण संस्थितां श्रीं ह्रीं क्लीं बीजरूपां तां वन्दे भक्तिपरायणां। नारीणां कुलरक्षायै नराणां च कृपालुके गूढमन्त्रजपप्रिया नमस्ते कुलपूजिते। दीनबन्धुं कृपामय्यं दारिद्र्यं हरवल्लभे। त्वमेव मातरं जान्मि रक्ष मां भयतः सदा। गूढपूजा समायुक्ता ये त्वां भक्त्या स्मरन्ति च तेषां कष्टं नश्यन्त्येव सिद्धिर्भवति निश्चिता। एषा रक्षा कुलस्तुतिः गुप्तदेव्यै समर्पिता। यः पठेत् श्रद्धया नित्यं स जातो न भयङ्करः। नमस्ते गुप्तरूपेण कुलसंरक्षणेश्वरी भक्तानां वरदा नित्यं दुर्गां दुष्टविनाशिनीं। कुलदोषप्रशमने त्वं शक्तिः परमेश्वरी गृहशान्तिप्रदात्री च नमो गुप्ते नमोऽस्तु ते। पितृशापहरां देवी ग्रहपीडाप्रणाशिनी रक्ष मां सर्वदा माता भवदया नमोऽस्तु ते। दुश्चिन्ता दुःस्वप्ननाशे त्वं हि शरणदायिनी गूढसेव्ये महेशानि कुलदेवी नमोऽस्तु ते। सर्वरोगहरां देवी सङ्कटत्राणकारिणीं शुभदां मङ्गलां देवीं नमामि कुलदेव्यतां। सदा गुप्तगृहस्थायै मातृरूपेण संस्थितां श्रीं ह्रीं क्लीं बीजरूपां तां वन्दे भक्तिपरायणां। नारीणां कुलरक्षायै नराणां च कृपालुके गूढमन्त्रजपप्रिया नमस्ते कुलपूजिते। दीनबन्धुं कृपामय्यं दारिद्र्यं हरवल्लभे त्वमेव मातरं जान्मि रक्ष मां भयतः सदा। गूढपूजा समायुक्ता ये त्वां भक्त्या स्मरन्ति च तेषां कष्टं नश्यन्त्येव सिद्धिर्भवति निश्चिता। एषा रक्षा कुलस्तुतिः गुप्तदेव्यै समर्पिता। यः पठेत् श्रद्धया नित्यं स जातो न भयङ्करः। नमस्ते गुप्तरूपेण कुलसंरक्षणेश्वरी भक्तानां वरदा नित्यं दुर्गां दुष्टविनाशिनीं। कुलदोषप्रशमने त्वं शक्तिः परमेश्वरी गृहशान्तिप्रदात्री च नमो गुप्ते नमोऽस्तु ते। पितृशापहरां देवी ग्रहपीडाप्रणाशिनी रक्ष मां सर्वदा माता भवदया नमोऽस्तु ते। दुश्चिन्ता दुःस्वप्ननाशे त्वं हि शरणदायिनी गूढसेव्ये महेशानि कुलदेवी नमोऽस्तु ते। सर्वरोगहरां देवी सङ्कटत्राणकारिणीं शुभदां मङ्गलां देवीं नमामि कुलदेव्यतां। सदा गुप्तगृहस्थायै मातृरूपेण संस्थितां श्रीं ह्रीं क्लीं बीजरूपां तां वन्दे भक्तिपरायणां। नारीणां कुलरक्षायै नराणां च कृपालुके गूढमन्त्रजपप्रिया नमस्ते कुलपूजिते। दीनबन्धुं कृपामय्यं दारिद्र्यं हरवल्लभे त्वमेव मातरं जान्मि रक्ष मां भयतः सदा। गूढपूजा समायुक्ता ये त्वां भक्त्या स्मरन्ति च तेषां कष्टं नश्यन्त्येव सिद्धिर्भवति निश्चिता। एषा रक्षा कुलस्तुतिः गुप्तदेव्यै समर्पिता। यः पठेत् श्रद्धया नित्यं स जातो न भयङ्करः। नमस्ते गुप्तरूपेण कुलसंरक्षणेश्वरी भक्तानां वरदा नित्यं दुर्गां दुष्टविनाशिनीं। कुलदोषप्रशमने त्वं शक्तिः परमेश्वरी गृहशान्तिप्रदात्री च नमो गुप्ते नमोऽस्तु ते। पितृशापहरां देवी ग्रहपीडाप्रणाशिनी रक्ष मां सर्वदा माता भवदया नमोऽस्तु ते। दुश्चिन्ता दुःस्वप्ननाशे त्वं हि शरणदायिनी गूढसेव्ये महेशानी कुलदेवी नमोऽस्तु ते। सर्वरोगहरां देवी सङ्कटत्राणकारिणीं शुभदां मङ्गलां देवीं नमामि कुलदेव्यतां। सदा गुप्तगृहस्थायै मातृरूपेण संस्थितां श्रीं ह्रीं क्लीं बीजरूपां तां वन्दे भक्तिपरायणां। नारीणां कुलरक्षायै नराणां च कृपालुके गूढमन्त्रजपप्रिया नमस्ते कुलपूजिते। दीनबन्धुं कृपामय्यं दारिद्र्यं हरवल्लभे त्वमेव मातरं जान्मि रक्ष मां भयतः सदा। गूढपूजा समायुक्ता ये त्वां भक्त्या स्मरन्ति च तेषां कष्टं नश्यन्त्येव सिद्धिर्भवति निश्चिता। एषा रक्षा कुलस्तुतिः गुप्तदेव्यै समर्पिता। यः पठेत् श्रद्धया नित्यं स जातो न भयङ्करः। नमस्ते गुप्तरूपेण कुलसंरक्षणेश्वरी भक्तानां वरदा नित्यं दुर्गां दुष्टविनाशिनीं। कुलदोषप्रशमने त्वं शक्तिः परमेश्वरी गृहशान्तिप्रदात्री च नमो गुप्ते नमोऽस्तु ते। पितृशापहरां देवी ग्रहपीडाप्रणाशिनी रक्ष मां सर्वदा माता भवदया नमोऽस्तु ते। दुश्चिन्ता दुःस्वप्ननाशे त्वं हि शरणदायिनी गूढसेव्ये महेशानी कुलदेवी नमोऽस्तु ते। सर्वरोगहरां देवी सङ्कटत्राणकारिणीं शुभदां मङ्गलां देवीं नमामि कुलदेव्यतां। सदा गुप्तगृहस्थायै मातृरूपेण संस्थितां श्रीं ह्रीं क्लीं बीजरूपां तां वन्दे भक्तिपरायणां। नारीणां कुलरक्षायै नराणां च कृपालुके गूढमन्त्रजपप्रिया नमस्ते कुलपूजिते। दीनबन्धुं कृपामय्यं दारिद्र्यं हरवल्लभे त्वमेव मातरं जान्मि रक्ष मां भयतः सदा। गूढपूजा समायुक्ता ये त्वां भक्त्या स्मरन्ति च तेषां कष्टं नश्यन्त्येव सिद्धिर्भवति निश्चिता। एषा रक्षा कुलस्तुतिः गुप्तदेव्यै समर्पिता। यः पठेत् श्रद्धया नित्यं स जातो न भयङ्करः। नमस्ते गुप्तरूपेण कुलसंरक्षणेश्वरी भक्तानां वरदा नित्यं दुर्गां दुष्टविनाशिनीं। कुलदोषप्रशमने त्वं शक्तिः परमेश्वरी गृहशान्तिप्रदात्री च नमो गुप्ते नमोऽस्तु ते। पितृशापहरां देवी ग्रहपीडाप्रणाशिनी रक्ष मां सर्वदा माता भवदया नमोऽस्तु ते। दुश्चिन्ता दुःस्वप्ननाशे त्वं हि शरणदायिनी गूढसेव्ये महेशानी कुलदेवी नमोऽस्तु ते। सर्वरोगहरां देवी सङ्कटत्राणकारिणीं शुभदां मङ्गलां देवीं नमामि कुलदेव्यतां। सदा गुप्तगृहस्थायै मातृरूपेण संस्थितां श्रीं ह्रीं क्लीं बीजरूपां तां वन्दे भक्तिपरायणां। नारीणां कुलरक्षायै नराणां च कृपालुके गूढमन्त्रजपप्रिया नमस्ते कुलपूजिते। दीनबन्धुं कृपामय्यं दारिद्र्यं हरवल्लभे त्वमेव मातरं जान्मि रक्ष मां भयतः सदा। गूढपूजा समायुक्ता ये त्वां भक्त्या स्मरन्ति च तेषां कष्टं नश्यन्त्येव सिद्धिर्भवति निश्चिता। एषा रक्षा कुलस्तुतिः गुप्तदेव्यै समर्पिता। यः पठेत् श्रद्धया नित्यं स जातो न भयङ्करः। नमस्ते गुप्तरूपेण कुलसंरक्षणेश्वरी भक्तानां वरदा नित्यं दुर्गां दुष्टविनाशिनीं। कुलदोषप्रशमने त्वं शक्तिः परमेश्वरी गृहशान्तिप्रदात्री च नमो गुप्ते नमोऽस्तु ते। पितृशापहरां देवी ग्रहपीडाप्रणाशिनी रक्ष मां सर्वदा माता भवदया नमोऽस्तु ते। दुश्चिन्ता दुःस्वप्ननाशे त्वं हि शरणदायिनी गूढसेव्ये महेशानी कुलदेवी नमोऽस्तु ते। सर्वरोगहरां देवी सङ्कटत्राणकारिणीं शुभदां मङ्गलां देवीं नमामि कुलदेव्यतां। सदा गुप्तगृहस्थायै मातृरूपेण संस्थितां श्रीं ह्रीं क्लीं बीजरूपां तां वन्दे भक्तिपरायणां। नारीणां कुलरक्षायै नराणां च कृपालुके गूढमन्त्रजपप्रिया नमस्ते कुलपूजिते। दीनबन्धुं कृपामय्यं दारिद्र्यं हरवल्लभे त्वमेव मातरं जान्मि रक्ष मां भयतः सदा। गूढपूजा समायुक्ता ये त्वां भक्त्या स्मरन्ति च तेषां कष्टं नश्यन्त्येव सिद्धिर्भवति निश्चिता। एषा रक्षा कुलस्तुतिः गुप्तदेव्यै समर्पिता। यः पठेत् श्रद्धया नित्यं स जातो न भयङ्करः। नमस्ते गुप्तरूपेण कुलसंरक्षणेश्वरी भक्तानां वरदा नित्यं दुर्गां दुष्टविनाशिनीं। कुलदोषप्रशमने त्वं शक्तिः परमेश्वरी गृहशान्तिप्रदात्री च नमो गुप्ते नमोऽस्तु ते। पितृशापहरां देवी ग्रहपीडाप्रणाशिनी रक्ष मां सर्वदा माता भवदया नमोऽस्तु ते। दुश्चिन्ता दुःस्वप्ननाशे त्वं हि शरणदायिनी गूढसेव्ये महेशानी कुलदेवी नमोऽस्तु ते। सर्वरोगहरां देवी सङ्कटत्राणकारिणीं शुभदां मङ्गलां देवीं नमामि कुलदेव्यतां। सदा गुप्तगृहस्थायै मातृरूपेण संस्थितां श्रीं ह्रीं क्लीं बीजरूपां तां वन्दे भक्तिपरायणां। नारीणां कुलरक्षायै नराणां च कृपालुके गूढमन्त्रजपप्रिया नमस्ते कुलपूजिते। दीनबन्धुं कृपामय्यं दारिद्र्यं हरवल्लभे त्वमेव मातरं जान्मि रक्ष मां भयतः सदा। गूढपूजा समायुक्ता ये त्वां भक्त्या स्मरन्ति च तेषां कष्टं नश्यन्त्येव। सिद्धिर्भवति निश्चिता। एषा रक्षा कुलस्तुतिः गुप्तदेव्यै समर्पिता। यः पठेत् श्रद्धया नित्यं स जातो न भयङ्करः। नमस्ते गुप्तरूपेण कुलसंरक्षणेश्वरी। भक्तानां वरदा नित्यं दुर्गां दुष्टविनाशिनीं। कुलदोषप्रशमने त्वं शक्तिः परमेश्वरी। गृहशान्तिप्रदात्री च नमो गुप्ते नमोऽस्तु ते। पितृशापहरां देवी ग्रहपीडाप्रणाशिनी। रक्ष मां सर्वदा माता भवदया नमोऽस्तु ते। दुश्चिन्ता दुःस्वप्ननाशे त्वं हि शरणदायिनी। गूढसेव्ये महेशानी कुलदेवी नमोऽस्तु ते। सर्वरोगहरां देवी सङ्कटत्राणकारिणीं। शुभदां मङ्गलां देवीं नमामि कुलदेव्यतां। सदा गुप्तगृहस्थायै मातृरूपेण संस्थितां। श्रीं ह्रीं क्लीं बीजरूपां तां वन्दे भक्तिपरायणां। नारीणां कुलरक्षायै नराणां च कृपालुके। गूढमन्त्रजपप्रिया नमस्ते कुलपूजिते। दीनबन्धुं कृपामय्यं दारिद्र्यं हरवल्लभे। त्वमेव मातरं जान्मि रक्ष मां भयतः सदा। गूढपूजा समायुक्ता ये त्वां भक्त्या स्मरन्ति च। तेषां कष्टं नश्यन्त्येव सिद्धिर्भवति निश्चिता। एषा रक्षा कुलस्तुतिः गुप्तदेव्यै समर्पिता। यः पठेत् श्रद्धया नित्यं स जातो न भयङ्करः। नमस्ते गुप्तरूपेण कुलसंरक्षणेश्वरी। भक्तानां वरदा नित्यं दुर्गां दुष्टविनाशिनीं। कुलदोषप्रशमने त्वं शक्तिः परमेश्वरी। गृहशान्तिप्रदात्री च नमो गुप्ते नमोऽस्तु ते। पितृशापहरां देवी ग्रहपीडाप्रणाशिनी। रक्ष मां सर्वदा माता भवदया नमोऽस्तु ते। दुश्चिन्ता दुःस्वप्ननाशे त्वं हि शरणदायिनी। गूढसेव्ये महेशानी कुलदेवी नमोऽस्तु ते। सर्वरोगहरां देवी सङ्कटत्राणकारिणीं। शुभदां मङ्गलां देवीं नमामि कुलदेव्यतां। सदा गुप्तगृहस्थायै मातृरूपेण संस्थितां। श्रीं ह्रीं क्लीं बीजरूपां तां वन्दे भक्तिपरायणां। नारीणां कुलरक्षायै नराणां च कृपालुके। गूढमन्त्रजपप्रिया नमस्ते कुलपूजिते। दीनबन्धुं कृपामय्यं दारिद्र्यं हरवल्लभे। त्वमेव मातरं जान्मि रक्ष मां भयतः सदा। गूढपूजा समायुक्ता ये त्वां भक्त्या स्मरन्ति च। तेषां कष्टं नश्यन्त्येव सिद्धिर्भवति निश्चिता। एषा रक्षा कुलस्तुतिः गुप्तदेव्यै समर्पिता। यः पठेत् श्रद्धया नित्यं स जातो न भयङ्करः। नमस्ते गुप्तरूपेण कुलसंरक्षणेश्वरी। भक्तानां वरदा नित्यं दुर्गां दुष्टविनाशिनीं। कुलदोषप्रशमने त्वं शक्तिः परमेश्वरी। गृहशान्तिप्रदात्री च नमो गुप्ते नमोऽस्तु ते। पितृशापहरां देवी ग्रहपीडाप्रणाशिनी। रक्ष मां सर्वदा माता भवदया नमोऽस्तु ते। दुश्चिन्ता दुःस्वप्ननाशे त्वं हि शरणदायिनी। गूढसेव्ये महेशानि कुलदेवी नमोऽस्तु ते। सर्वरोगहरां देवी सङ्कटत्राणकारिणीं शुभदां मङ्गलां देवीं नमामि कुलदेव्यतां। सदा गुप्तगृहस्थायै मातृरूपेण संस्थितां श्रीं ह्रीं क्लीं बीजरूपां तां वन्दे भक्तिपरायणां। नारीणां कुलरक्षायै नराणां च कृपालुके गूढमन्त्रजपप्रिया नमस्ते कुलपूजिते। दीनबन्धुं कृपामय्यं दारिद्र्यं हरवल्लभे त्वमेव मातरं जान्मि रक्ष मां भयतः सदा। गूढपूजा समायुक्ता ये त्वां भक्त्या स्मरन्ति च तेषां कष्टं नश्यन्त्येव सिद्धिर्भवति निश्चिता। एषा रक्षा कुलस्तुतिः गुप्तदेव्यै समर्पिता। यः पठेत् श्रद्धया नित्यं स जातो न भयङ्करः। नमस्ते गुप्तरूपेण कुलसंरक्षणेश्वरी भक्तानां वरदा नित्यं दुर्गां दुष्टविनाशिनीं। कुलदोषप्रशमने त्वं शक्तिः परमेश्वरी गृहशान्तिप्रदात्री च नमो गुप्ते नमोऽस्तु ते। पितृशापहरां देवी ग्रहपीडाप्रणाशिनी रक्ष मां सर्वदा माता भवदया नमोऽस्तु ते। दुश्चिन्ता दुःस्वप्ननाशे त्वं हि शरणदायिनी। गूढसेव्ये महेशानि कुलदेवी नमोऽस्तु ते। सर्वरोगहरां देवी सङ्कटत्राणकारिणीं शुभदां मङ्गलां देवीं नमामि कुलदेव्यतां। सदा गुप्तगृहस्थायै मातृरूपेण संस्थितां श्रीं ह्रीं क्लीं बीजरूपां तां वन्दे भक्तिपरायणां। नारीणां कुलरक्षायै नराणां च कृपालुके गूढमन्त्रजपप्रिया नमस्ते कुलपूजिते। दीनबन्धुं कृपामय्यं दारिद्र्यं हरवल्लभे त्वमेव मातरं जान्मि रक्ष मां भयतः सदा। गूढपूजा समायुक्ता ये त्वां भक्त्या स्मरन्ति च तेषां कष्टं नश्यन्त्येव सिद्धिर्भवति निश्चिता। एषा रक्षा कुलस्तुतिः गुप्तदेव्यै समर्पिता। यः पठेत् श्रद्धया नित्यं स जातो न भयङ्करः। नमस्ते गुप्तरूपेण कुलसंरक्षणेश्वरी भक्तानां वरदा नित्यं दुर्गां दुष्टविनाशिनीं। कुलदोषप्रशमने त्वं शक्तिः परमेश्वरी गृहशान्तिप्रदात्री च नमो गुप्ते नमोऽस्तु ते। पितृशापहरां देवी ग्रहपीडाप्रणाशिनी रक्ष मां सर्वदा माता भवदया नमोऽस्तु ते। दुश्चिन्ता दुःस्वप्ननाशे त्वं हि शरणदायिनी। गूढसेव्ये महेशानि कुलदेवी नमोऽस्तु ते। सर्वरोगहरां देवी सङ्कटत्राणकारिणीं शुभदां मङ्गलां देवीं नमामि कुलदेव्यतां। सदा गुप्तगृहस्थायै मातृरूपेण संस्थितां श्रीं ह्रीं क्लीं बीजरूपां तां वन्दे भक्तिपरायणां। नारीणां कुलरक्षायै। नराणां च कृपालोके गूढमन्त्रजपप्रिया नमस्ते कुलपूजिते। दीनबन्धुं कृपामय्यं दारिद्र्यं हरवल्लभे त्वमेव मातरं जान्मि रक्ष मां भयतः सदा। गूढपूजा समायुक्ता ये त्वां भक्त्या स्मरन्ति च तेषां कष्टं नश्यन्त्येव सिद्धिर्भवति निश्चिता। एषा रक्षा कुलस्तुतिः गुप्तदेव्यै समर्पिता। यः पठेत् श्रद्धया नित्यं स जातो न भयङ्करः। नमस्ते गुप्तरूपेण कुलसंरक्षणेश्वरी भक्तानां वरदा नित्यं दुर्गां दुष्टविनाशिनीं। कुलदोषप्रशमने त्वं शक्तिः परमेश्वरी गृहशान्तिप्रदात्री च नमो गुप्ते नमोऽस्तु ते। पितृशापहरां देवी ग्रहपीडाप्रणाशिनी रक्ष मां सर्वदा माता भवदया नमोऽस्तु ते। दुश्चिन्ता दुःस्वप्ननाशे त्वं हि शरणदायिनी गूढसेव्ये महेशानी कुलदेवी नमोऽस्तु ते। सर्वरोगहरां देवी सङ्कटत्राणकारिणीं शुभदां मङ्गलां देवीं नमामि कुलदेव्यतां। सदा गुप्तगृहस्थायै मातृरूपेण संस्थितां श्रीं ह्रीं क्लीं बीजरूपां तां वन्दे भक्तिपरायणां। नारीणां कुलरक्षायै नराणां च कृपालुके गूढमन्त्रजपप्रिया नमस्ते कुलपूजिते। दीनबन्धुं कृपामय्यं दारिद्र्यं हरवल्लभे त्वमेव मातरं जान्मि रक्ष मां भयतः सदा। गूढपूजा समायुक्ता ये त्वां भक्त्या स्मरन्ति च तेषां कष्टं नश्यन्त्येव सिद्धिर्भवति निश्चिता। एषा रक्षा कुलस्तुतिः गुप्तदेव्यै समर्पिता। यः पठेत् श्रद्धया नित्यं स जातो न भयङ्करः। नमस्ते गुप्तरूपेण कुलसंरक्षणेश्वरी भक्तानां वरदा नित्यं दुर्गां दुष्टविनाशिनीं। कुलदोषप्रशमने त्वं शक्तिः परमेश्वरी गृहशान्तिप्रदात्री च नमो गुप्ते नमोऽस्तु ते। पितृशापहरां देवी ग्रहपीडाप्रणाशिनी रक्ष मां सर्वदा माता भवदया नमोऽस्तु ते। दुश्चिन्ता दुःस्वप्ननाशे त्वं हि शरणदायिनी गूढसेव्ये महेशानी कुलदेवी नमोऽस्तु ते। सर्वरोगहरां देवी सङ्कटत्राणकारिणीं शुभदां मङ्गलां देवीं नमामि कुलदेव्यतां। सदा गुप्तगृहस्थायै मातृरूपेण संस्थितां श्रीं ह्रीं क्लीं बीजरूपां तां वन्दे भक्तिपरायणां। नारीणां कुलरक्षायै नराणां च कृपालुके गूढमन्त्रजपप्रिया नमस्ते कुलपूजिते। दीनबन्धुं कृपामय्यं दारिद्र्यं हरवल्लभे त्वमेव मातरं जान्मि रक्ष मां भयतः सदा। गूढपूजा समायुक्ता ये त्वां भक्त्या स्मरन्ति च तेषां कष्टं नश्यन्त्येव सिद्धिर्भवति निश्चिता। एषा रक्षा कुलस्तुतिः गुप्तदेव्यै समर्पिता। यः पठेत् श्रद्धया नित्यं स जातो न भयङ्करः। नमस्ते गुप्तरूपेण कुलसंरक्षणेश्वरी भक्तानां वरदा नित्यं दुर्गां दुष्टविनाशिनीं कुलदोषप्रशमने त्वं शक्तिः परमेश्वरी गृहशान्तिप्रदात्री च नमो गुप्ते नमोऽस्तु ते। पितृशापहरां देवी ग्रहपीडाप्रणाशिनी रक्ष मां सर्वदा माता भवदया नमोऽस्तु ते। दुश्चिन्ता दुःस्वप्ननाशे त्वं हि शरणदायिनी गूढसेव्ये महेशानि कुलदेवी नमोऽस्तु ते। सर्वरोगहरां देवी सङ्कटत्राणकारिणीं शुभदां मङ्गलां देवीं नमामि कुलदेव्यतां। सदा गुप्तगृहस्थायै मातृरूपेण संस्थितां श्रीं ह्रीं क्लीं बीजरूपां तां वन्दे भक्तिपरायणां। नारीणां कुलरक्षायै नराणां च कृपालुके गूढमन्त्रजपप्रिया नमस्ते कुलपूजिते। दीनबन्धुं कृपामय्यं दारिद्र्यं हरवल्लभे त्वमेव मातरं जान्मि रक्ष मां भयतः सदा। गूढपूजा समायुक्ता ये त्वां भक्त्या स्मरन्ति च तेषां कष्टं नश्यन्त्येव सिद्धिर्भवति निश्चिता। एषा रक्षा कुलस्तुतिः गुप्तदेव्यै समर्पिता यः पठेत् श्रद्धया नित्यं स जातो न भयङ्करः। नमस्ते गुप्तरूपेण कुलसंरक्षणेश्वरी भक्तानां वरदा नित्यं दुर्गां दुष्टविनाशिनीं कुलदोषप्रशमने त्वं शक्तिः परमेश्वरी गृहशान्तिप्रदात्री च नमो गुप्ते नमोऽस्तु ते। पितृशापहरां देवी ग्रहपीडाप्रणाशिनी रक्ष मां सर्वदा माता भवदया नमोऽस्तु ते। दुश्चिन्ता दुःस्वप्ननाशे त्वं हि शरणदायिनी गूढसेव्ये महेशानि कुलदेवी नमोऽस्तु ते। सर्वरोगहरां देवी सङ्कटत्राणकारिणीं शुभदां मङ्गलां देवीं नमामि कुलदेव्यतां। सदा गुप्तगृहस्थायै मातृरूपेण संस्थितां श्रीं ह्रीं क्लीं बीजरूपां तां वन्दे भक्तिपरायणां। नारीणां कुलरक्षायै नराणां च कृपालुके गूढमन्त्रजपप्रिया नमस्ते कुलपूजिते। दीनबन्धुं कृपामय्यं दारिद्र्यं हरवल्लभे त्वमेव मातरं जान्मि रक्ष मां भयतः सदा। गूढपूजा समायुक्ता ये त्वां भक्त्या स्मरन्ति च तेषां कष्टं नश्यन्त्येव सिद्धिर्भवति निश्चिता। एषा रक्षा कुलस्तुतिः गुप्तदेव्यै समर्पिता यः पठेत् श्रद्धया नित्यं स जातो न भयङ्करः। नमस्ते गुप्तरूपेण कुलसंरक्षणेश्वरी भक्तानां वरदा नित्यं दुर्गां दुष्टविनाशिनीं कुलदोषप्रशमने त्वं शक्तिः परमेश्वरी गृहशान्तिप्रदात्री च नमो गुप्ते नमोऽस्तु ते। पितृशापहरां देवी ग्रहपीडाप्रणाशिनी रक्ष मां सर्वदा माता भवदया नमोऽस्तु ते। दुश्चिन्ता दुःस्वप्ननाशे त्वं हि शरणदायिनी गूढसेव्ये महेशानि। कुलदेवी नमोऽस्तु ते। सर्वरोगहरां देवी सङ्कटत्राणकारिणीं शुभदां मङ्गलां देवीं नमामि कुलदेव्यतां। सदा गुप्तगृहस्थायै मातृरूपेण संस्थितां श्रीं ह्रीं क्लीं बीजरूपां तां वन्दे भक्तिपरायणां। नारीणां कुलरक्षायै नराणां च कृपालुके गूढमन्त्रजपप्रिया नमस्ते कुलपूजिते। दीनबन्धुं कृपामय्यं दारिद्र्यं हरवल्लभे त्वमेव मातरं जान्मि रक्ष मां भयतः सदा। गूढपूजा समायुक्ता ये त्वां भक्त्या स्मरन्ति च तेषां कष्टं नश्यन्त्येव सिद्धिर्भवति निश्चिता। एषा रक्षा कुलस्तुतिः गुप्तदेव्यै समर्पिता। यः पठेत् श्रद्धया नित्यं स जातो न भयङ्करः। नमस्ते गुप्तरूपेण कुलसंरक्षणेश्वरी भक्तानां वरदा नित्यं दुर्गां दुष्टविनाशिनीं। कुलदोषप्रशमने त्वं शक्तिः परमेश्वरी गृहशान्तिप्रदात्री च नमो गुप्ते नमोऽस्तु ते। पितृशापहरां देवी ग्रहपीडाप्रणाशिनी रक्ष मां सर्वदा माता भवदया नमोऽस्तु ते। दुश्चिन्ता दुःस्वप्ननाशे त्वं हि शरणदायिनी गूढसेव्ये महेशानी कुलदेवी नमोऽस्तु ते। सर्वरोगहरां देवी सङ्कटत्राणकारिणीं शुभदां मङ्गलां देवीं नमामि कुलदेव्यतां। सदा गुप्तगृहस्थायै मातृरूपेण संस्थितां श्रीं ह्रीं क्लीं बीजरूपां तां वन्दे भक्तिपरायणां। नारीणां कुलरक्षायै नराणां च कृपालुके गूढमन्त्रजपप्रिया नमस्ते कुलपूजिते। दीनबन्धुं कृपामय्यं दारिद्र्यं हरवल्लभे त्वमेव मातरं जान्मि रक्ष मां भयतः सदा। गूढपूजा समायुक्ता ये त्वां भक्त्या स्मरन्ति च तेषां कष्टं नश्यन्त्येव सिद्धिर्भवति निश्चिता। एषा रक्षा कुलस्तुतिः गुप्तदेव्यै समर्पिता। यः पठेत् श्रद्धया नित्यं स जातो न भयङ्करः। नमस्ते गुप्तरूपेण कुलसंरक्षणेश्वरी भक्तानां वरदा नित्यं दुर्गां दुष्टविनाशिनीं। कुलदोषप्रशमने त्वं शक्तिः परमेश्वरी गृहशान्तिप्रदात्री च नमो गुप्ते नमोऽस्तु ते। पितृशापहरां देवी ग्रहपीडाप्रणाशिनी रक्ष मां सर्वदा माता भवदया नमोऽस्तु ते। दुश्चिन्ता दुःस्वप्ननाशे त्वं हि शरणदायिनी गूढसेव्ये महेशानी कुलदेवी नमोऽस्तु ते। सर्वरोगहरां देवी सङ्कटत्राणकारिणीं शुभदां मङ्गलां देवीं नमामि कुलदेव्यतां। सदा गुप्तगृहस्थायै मातृरूपेण संस्थितां श्रीं ह्रीं क्लीं बीजरूपां तां वन्दे भक्तिपरायणां। नारीणां कुलरक्षायै नराणां च कृपालुके गूढमन्त्रजपप्रिया नमस्ते कुलपूजिते। दीनबन्धुं कृपामय्यं दारिद्र्यं हरवल्लभे। त्वमेव मातरं जान्मि रक्ष मां भयतः सदा। गूढपूजा समायोक्ता ये त्वां भक्त्या स्मरन्ति च तेषां कष्टं नश्यन्त्येव सिद्धिर्भवति निश्चिता। एषा रक्षा कुलस्तुतिः गुप्तदेव्यै समर्पिता। यः पठेत् श्रद्धया नित्यं स जातो न भयङ्करः। नमस्ते गुप्तरूपेण कुलसंरक्षणेश्वरी भक्तानां वरदा नित्यं दुर्गां दुष्टविनाशिनीं। कुलदोषप्रशमने त्वं शक्तिः परमेश्वरी गृहशान्तिप्रदात्री च नमो गुप्ते नमोऽस्तु ते। पितृशापहरां देवी ग्रहपीडाप्रणाशिनी रक्ष मां सर्वदा माता भवदया नमोऽस्तु ते। दुश्चिन्ता दुःस्वप्ननाशे त्वं हि शरणदायिनी गूढसेव्ये महेशानि कुलदेवी नमोऽस्तु ते। सर्वरोगहरां देवी सङ्कटत्राणकारिणीं शुभदां मङ्गलां देवीं नमामि कुलदेव्यतां। सदा गुप्तगृहस्थायै मातृरूपेण संस्थितां श्रीं ह्रीं क्लीं बीजरूपां तां वन्दे भक्तिपरायणां। नारीणां कुलरक्षायै नराणां च कृपालुके गूढमन्त्रजपप्रिया नमस्ते कुलपूजिते। दीनबन्धुं कृपामय्यं दारिद्र्यं हरवल्लभे त्वमेव मातरं जान्मि रक्ष मां भयतः सदा। गूढपूजा समायोक्ता ये त्वां भक्त्या स्मरन्ति च तेषां कष्टं नश्यन्त्येव सिद्धिर्भवति निश्चिता। एषा रक्षा कुलस्तुतिः गुप्तदेव्यै समर्पिता। यः पठेत् श्रद्धया नित्यं स जातो न भयङ्करः। नमस्ते गुप्तरूपेण कुलसंरक्षणेश्वरी भक्तानां वरदा नित्यं दुर्गां दुष्टविनाशिनीं। कुलदोषप्रशमने त्वं शक्तिः परमेश्वरी गृहशान्तिप्रदात्री च नमो गुप्ते नमोऽस्तु ते। पितृशापहरां देवी ग्रहपीडाप्रणाशिनी रक्ष मां सर्वदा माता भवदया नमोऽस्तु ते। दुश्चिन्ता दुःस्वप्ननाशे त्वं हि शरणदायिनी गूढसेव्ये महेशानि कुलदेवी नमोऽस्तु ते। सर्वरोगहरां देवी सङ्कटत्राणकारिणीं शुभदां मङ्गलां देवीं नमामि कुलदेव्यतां। सदा गुप्तगृहस्थायै मातृरूपेण संस्थितां श्रीं ह्रीं क्लीं बीजरूपां तां वन्दे भक्तिपरायणां। नारीणां कुलरक्षायै नराणां च कृपालुके गूढमन्त्रजपप्रिया नमस्ते कुलपूजिते। दीनबन्धुं कृपामय्यं दारिद्र्यं हरवल्लभे त्वमेव मातरं जान्मि रक्ष मां भयतः सदा। गूढपूजा समायोक्ता ये त्वां भक्त्या स्मरन्ति च तेषां कष्टं नश्यन्त्येव सिद्धिर्भवति निश्चिता। एषा रक्षा कुलस्तुतिः गुप्तदेव्यै समर्पिता। यः पठेत् श्रद्धया नित्यं स जातो न भयङ्करः। श्रीगुप्तकुलदेवी रक्षा स्तोत्रं श्रीगुप्तकुलदेव्यार्पणमस्तु।